గోవింద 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 स्तृणाहि पुरोडाशान् पुरोडाशागुम् अलङ्कुरु कुर्विति इति यज्ञम् यज्ञमेव एवापजित्य अपजित्य पुनः अपजित्येत्यपजित्य पुनस्तन्बाणाः तन्बाणायन्ति यन्त्यङ्गारैः अंगारैर्द्वे द्वे सवने द्वे इति द्वे सवने सवने इति सवने विहरति हरति शलाकाभिः शलाकाभिस्तृतीयम् तृतीयगुं सशुक्रत्वाय सशुक्रत्वायाथो सशुक्रत्वायेति सशुक्रत्वाय अथोसम् अथो इत्यथो संभरति भरत्येव एवैनत् एनद्धिष्णियाः धिष्णिया वै वा अमुष्मिन् अमुष्मिल्लोके लोके सोमम् सोममरक्षन् अरक्षन्तेभ्यः तेभ्योऽधि अधिसोमम् सोममा आहरन् अहरन्तम् तमन्भवायन् अन्भवायन्तम् अन्भवायन्नित्यनो अवायन् तम् पर्यविशन् अविशन् यः य एवम् वेद वेद विन्दते विन्दते परिवेष्टारम् परिवेष्टारन्ते परिवेष्टारमिति परिवेष्टारम् ते सोमपीठेन सोमपीठेन सोमपीठेनेति सोमपीठेन व्यार्ध्यन्त आर्ध्यन्त ते देवेषु देवेषु सोमपीठम् सोमपीठमैच्छन्द सोमपीठमिति सोमपीठम् ऐच्छन्द तान् देवाः देवा अब्रुवन् अब्रुवन् द्वे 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 नामनि द्वे द्वे इति द्वे द्वे नामनि कुरुध्वम् नामनि इति नामनि कुरुध्वमथ अथ वाप्स्यथ आप्स्यथ न वा वेति इत्यग्नयः अग्नयो वै वा अथ धिष्णियाः धिष्णियास्तस्मात् तस्मात् विनामा ब्राह्मणः विनामेति द्विनामा ब्राह्मणोऽर्धुकः अर्धुकस्तेषां ये नेदिष्ठम् पर्यविशन्निति अविशन् ते सोमपीठमिति सोमपीठम् प्राप्नुवन् आप्नुवन्नाहवनीयः आहवनीय आग्नेध्रीयः आहवनीयजित्याहवनीयः आग्नेध्रीयो होत्रीयः आग्नेध्रीयजित्याग्नेध्रीयः होत्रीयो मार्जालीयः मार्जालीयस्तस्मात् तेषु जुह्वत्यतिहाय वषट् अतिहायेत्यतिहाय वषट् करोति ह्येते
एते सोमपीठेन सोमपीठेनार्ध्यन्त सोमपीठेनेति सोमपीठेन आर्ध्यन्त देवाः देवा वै याः याः प्राचीः प्राचीराहुतिः आहुतिरजुहवुः आहुतिरित्याहुतिः अजुहवुर्ये ये पुरस्तात् पुरस्तादसुराः असुरा आसन् आसन्तान् ताभिस्ताभिः ताभिः प्राणुदन्त अनुदन्तयाः याः प्रतीचीः प्रतीचीर्ये ये पश्चात् पश्चादसुराः असुरा आसन् आसन्तान् ताभिस्ताभिः ताभिरप अपानुदन्त अनुदन्त प्राचीः प्राचीरन्याः अन्या आहूतयः आहूतयो हूयन्ते आहूतय इत्याहुतयः हूयन्ते प्रत्यङ्आसीनः आसीनो धिष्ण्यजान् धिष्ण्यजान् व्याघारयति पश्चात् व्याघारयतीति आघारयति पश्चाच्च चैव एव पुरस्तात् पुरस्ताच्च च यजमानः यजमानो भ्रातृव्यान् प्रणुदते नुदते तस्मात् तस्मात् पराचीः प्रजाः प्रजा इति प्रजाः प्रपीयन्ते पीयन्ते प्रतीचीर्जायन्ते जायन्ते प्राणाः प्राणा वै प्राणा इति प्राणाः वा एते यद्धिष्णियाः धिष्णियायत् यदध्वर्युः अध्वर्युः धिष्णियान् अतिसर्पेत् प्राणान् अतिसर्पेदित्यति सर्पेत् प्राणान् प्राणानिति प्राणान् कर्षेत् प्रमायुकः स्यात् प्रमायुक इति प्रमायुकः स्यान्नाभिः नाभिर्वै वा एषा यज्ञस्य यद्धोता होतोर्ध्वः ऊर्ध्वः खलु वै नाभ्यै प्राणः प्राणो वाङ् प्राण इति प्राणः अवाङ्पाणः अपाणो यत् अपान इत्यपानः यदध्वर्युः अध्वर्युः होतारमतिसर्पेत् अतिसर्पेदपाणे अतिसर्पेदित्यति सर्पेत् अपाने प्राणम् अपान इत्यपाने प्राणम् दध्यात् प्राणमिति प्राणम् दध्यात् प्रमायुकः स्यात् प्रमायुक इति प्रमायुकः स्यान्नाध्वर्युः अध्वर्युरुप उपगायेत् गायेद्वाग्वीर्यः वाग्वीर्यो वै वाग्वीर्य इति वाग्वीर्यः वा अध्वर्युः यदध्वर्युः अध्वर्युरुपगायेत् उपगायेदुद्गात्रे उपगायेदित्युपगायेत् उद्गात्रे वाचम् उद्गात्र इत्युत् गात्रे वाचकं प्रयच्छेत् यच्छेदुपदासुका उपदासुकास्य उपदासुकेत्युपदासुका अस्य वाक् स्यात् ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति नासर्गस्थिते असर्गस्थिते सोमे असर्गस्थित इत्यसंस्थिते सोमे अध्वर्युः प्रत्यङ्सदः सतोति अतीयात् यादथ अथ कथा दाक्षिणानि होतुमेति येति यामो हि
हि सः स तेषाम् कस्मै कस्माः अह देवाः देवायामम् यामम् वा यामम् अयामम् वा नो अनुज्ञास्यन्ति ज्ञास्यन्तीति इत्युत्तरेण उत्तरेणाग्नीध्रम् उत्तरेणेत्युत्तरेण आग्नीध्रम् परीत्य आग्नीध्रमित्याग्नीध्रम् परीत्य जुहोति परीत्येति परीत्य जुहोति दाक्षिणानि दाक्षिणानि न प्राणान् प्राणानिति प्राणान् संकर्षति कर्षति न्यन्ये अन्ये धिष्णिया उप्यन्ते नान्ये अन्ये यान् निबपति तेन निबपतीति निबपति तेन तान् प्रीणाति यान्न न निबपति यत् निबपतीति निबपति यदनुदिशति तेन अनुदिशतीत्यनुदिशति तेन तानिति सुवर्गाय वै सुवर्गायेति सुवहागाय वा एतानि लोकाय हूयन्ते यद्वै सर्जनानि द्वाभ्याम् गार्हपत्ये जुहोति गार्हपत्यगिति गार्हपत्ये जुहोति द्विपाद्यजमानः द्विपादिति द्वीपात् यजमानः प्रतिष्ठित्या आग्नेध्रे प्रतिष्ठित्या इति प्रतिष्ठित्यै आग्नेध्रे जुहोति आग्नेध्र इत्याग्नेध्रे जुहोत्यन्तरिक्षे अन्तरिक्ष एवा आक्रमते क्रमत आहवनीये जुहोति आहवनीय इत्याहवनीये जुहोति सुवर्गमेव सुवर्गमिति सुभागम् एनम् लोकम् गमयति देवान् वै सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकं यतो रक्षागुंसि जिघागुंसन् अजिघागुंसन्ते ते सोमेन राज्ञा रक्षागुंसि रक्षागुंस्यपहत्य अपहत्येत्यपहत्य आत्मानम् कृत्वा सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकमायन् रक्षसामनुपलाभायात्तः अनुपलाभायेत्यनुपलाभाय आत्तः सोमो भवत्यथ वैसर्जनानि जुहोति रक्षसामपहत्यै त्वम् अपहत्या इत्यपहत्यै त्वगो सोम तनोकृद्भ्यः तनोकृद्भ्यजिति तनोकृतेभ्यः इत्याह आह तनोकृतिति तनोकृत एष द्वेषोऽभ्योऽन्यकृतेभ्यः द्वेषोऽभ्यजिति द्वेषःभ्यः अन्यकृतेभ्य इति अन्यकृतेभ्यजित्यन्यकृतेभ्यः इत्याह आहान्यकृतानि अन्यकृतानीत्यन्यकृतानि हि रक्षागुंसि असि वरूथमिति इत्याह आहोरुणः न कृधीति इति वावैतत् एतदाह आह जुषाणो आज्यस्य वेत्विति इत्याह आहाप्तुमेव यजमानम् कृत्वा सुवर्गम् लोकम् सुवर्गमिति सुभागम्
लोकम् गमयति गमयति रक्षसाम् रक्षसामनुपलाभाय अनुपलाभाय अनुपलाभायेत्यनुपलाभाय आसोमम् सोमम् ददते ददत आग्रावण्णः ग्रावण्ण आवायव्यानि वायव्यान्या आद्रोणकलशम् द्रोणकलशमुत् द्रोणकलशमिति द्रोणकलशम् उत्पत्नीम् पत्नीमा आनयन्ति नयन्त्यनु अन्वनागुंसि अनागुंसि प्रवर्तयन्ति वर्तयन्ति यावत् यावदेव एवास्य अस्यास्ति अस्ति तेन सह सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमेति एति नयवत्या नयवत्यर्चा नयवत्येति नयवत्या ऋचाग्नीध्रे आग्नीध्रे जुहोति आग्नीध्रगित्याग्नीध्रे जुहोति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्याभिनीत्यै अभिनीत्यै ग्रावण्णः अभिनीत्या इत्यभिनीत्यै ग्रावण्णो वाजव्यानि वाजव्यानि द्रोणकलशम् द्रोणकलशमाग्नीध्रे द्रोणकलशमिति द्रोणकलशम् आग्नीध्र उप आग्नीध्रगित्याग्नीध्रे उपवासयति वासयति बिः ह्येनम् एनन्तैः तैर्गृह्णते गृह्णते यत् सः सहोपवासयेत् उपवासयेदपुवायेत उपवासयेदित्युपवासयेत् अपुवायेत सौम्या सौम्यर्चा ऋचा प्रपादयति पादयति स्वया स्वयैव एवैनम् एनम् देवतया देवतया प्रपादयति पादयत्यदित्याः अदित्याः सदः सदोऽसि अस्यदित्याः अदित्याः सदः सदा आसीद सीदेति इत्याह आह यथा यजुः यथा यजुरेव यथा यजुरिति यथा यजुः एवैतत् एतद्यजमानः यजमानो वै वा एतस्य पुरा गोप्ता भवति भवत्येषः एष वः वो देव सवितः सोमः सोम इति इत्याह आह सवितृप्रसूतः सवितृप्रसूत एव सवितृप्रसूत इति सवितृप्रसूतः एवैनम् एनम् देवताभ्यः प्रयच्छति यच्छत्येतत् एतत्त्वम् वगुं सोमदेवः देवो देवानुपागाः अगा इति इत्याह आह देवः देवो हि एषः एष सन् देवानुपैति उपैतीदम् उपैतीत्युपयेति इदमहम् मनुष्यः मनुष्यो मनुष्यानिति इत्याह आह मनुष्यः मनुष्यो हि एषः एष सन्मनुष्यानुपैति उपैति यत् उपैतीत्युपयेति यदेतत् एतद्यजुः यजुर्न ब्रूयादप्रजाः अप्रजा अपशुः अप्रजा इत्यप्रजाः अपशुर्यजमानः यजमानः स्यात् सह प्रजया सह प्रजयेति प्रजया सह राजः राजस्पोषेणेति इत्याह आह प्रजयैव प्रजयेति प्रजया एव पशुभिः सह पशुभिरिति पशुभिः सहेमम् इमम् लोकमुपावर्तते नमः उपावर्तत इत्युपावर्तते नमो
देवेभ्य इत्याह आह नमस्कारः नमस्कारो हि नमस्कार इति नमःकारः हि देवानागस्वधा स्वधा पितृभ्यः स्वधेति स्वधा पितृभ्य इति पितृभ्यः इत्याह आह स्वधाकारः स्वधाकारो हि स्वधाकार इति स्वधाकारः हि पितॄणामिदम् अहन्निः वरुणस्य पाशादिति इत्याह आह वरुणपाशादेव वरुणपाशादिति वरुणपाशात् एवनिः निर्मुच्यते अग्ने व्रतपत आत्मनः व्रतपत इति व्रतपते आत्मनः पूर्वा तनूरादेया आदेयेति आदेयेत्यादेया इत्याहुः आहुः कः को हि तद्वेद वेद यद्वसीयान् स्वे वशे भूते पुनर्वा ददाति न वा देति इति ग्रावाणो वै सोमस्य राज्ञो मलिम्लुसेनायः मलिम्लुसेनेति मलिम्लुसेना य एवं विद्वान् ग्रावण्णः आग्नेध्र उपभासयति आग्नेध्र इत्याग्नेध्रे उपभासयति न उपभासयतीत्युपभासयति नैनम् एनम् मलिम्लुसेना विन्दति मलिम्लुसेनेति मलिम्लुसेना विन्दतीति विन्दति वैष्णव्यर्चा ऋचा हुत्वा यूपमच्छैति एति वैष्णवो वै देवतया यूपस्वया स्वयैव एनम् देवतयाच्छैति एत्यति अन्यानगान्न उपागाम् अगामिति इत्याह आहाति अतिः ह्यन्यानेति येति अन्यानुपैति उपैत्यर्वाक् उपैतीत्युपयेति अर्वाक्त्वा परैरविदम् परो परैः अवरैरिति इत्याह अर्वाक्हि ह्येनम् परैर्विन्दति परो परैः अवरैस्तम् त्वाजुषे वैष्णवम् देवयज्ञायै इति देवयज्ञायै इत्याह आह देवयज्ञायै इति देवयज्ञायै ह्येनम् जुषते देवस्त्वा सविता मध्वानक्तो अनक्विति इत्याह आह तेजसैव एनमनक्ति अनक्त्योषधे त्राजस्वैनम् येनग्स्वधिते स्वधित इति स्वधिते मैनम् येन हिगुंसीदिति इत्याह आह वज्रो वै स्वधितिः शान्त्यै स्वधितिरिति स्वधितिः शान्त्यै स्वधितेर्वृक्षस्य स्वधितेरिति स्वधितेः
वृक्षस्य बिभ्यतः बिभ्यतः प्रथमेन शकलेन सह तेजः तेजः परा पतति यः प्रथमः शकलः परापतेत् सः परापतेदिति परापतेत् तमपि आहरेत् हरेत् सतेजसमिति स तेजसम् येनमा आहरति इमे वै लोका यूपात् प्रयतो बिभ्यति प्रयतजिति प्रयतः बिभ्यति दिवमग्रेण मा लेखीरन्तरिक्षम् मध्येन मा हिगुंसीरिति इत्याह आहैभ्यः येभ्य एवैनम् लोकेभ्यः शमयति वनस्पते शतबलुषोऽपि शतबलुषः रोहेति आव्रश्चने जुहोति जुहोति तस्मादाव्रश्चनात् वृक्षाणाम् भूयागुंस उत्तिष्ठन्ति सहस्रबलशा इति सहस्रबलशाः रुहेमेति इत्याह आशिषमित्याशिषम् एतामा शास्ते अनक्षसङ्गम् वृश्चेत् अनक्षसङ्गमित्यनक्षसङ्गम् यदक्षसङ्गम् वृश्चेत् अक्षसङ्गमित्यक्षसङ्गम् वृश्चेदधयीशम् यजमानस्य प्रमायुकग्रस्यात् प्रमायुकमिति प्रमायुकम् स्याद्यम् यम् कामयेत प्रतिष्ठितः अप्रतिष्ठितः स्यात् अप्रतिष्ठितवित्यप्रतिष्ठितः स्यादिति आरोहम् तस्मै वृश्चेदेशः एष वै वनस्पतीनामप्रतिष्ठितः अप्रतिष्ठितवित्यप्रतिष्ठितः अप्रतिष्ठितवित्यप्रतिष्ठितः एव भवति यम् कामयेत पशुः अपशुः स्यादिति अपर्णम् तस्मै शुष्काग्रम् वृश्चेत् शुष्काग्रमिति शुष्काग्रम् वृश्चेदेशः एष वै वनस्पतीनामपशव्यो पशुः अपशुरेव भवति यम् कामयेत पशुमान् स्यात् पशुमानिति पशुमान् स्यादिति बहुपर्णम् तस्मै बहुशाखम् वृश्चेत् बहुशाखमिति बहुशाखम् वृश्चेदेशः एष वै वनस्पतीनाम् पशव्यः पशुमानिति पशुमान् एव भवति प्रतिष्ठितम् वृश्चेत् प्रतिष्ठितमिति प्रतिष्ठितम् वृश्चेत् प्रतिष्ठाकामस्यैषः प्रतिष्ठाकामस्येति प्रतिष्ठाकामस्य एष वै वनस्पतीनाम् प्रतिष्ठितो यः प्रतिष्ठितमिति प्रतिष्ठितः यः समे भूम्यै स्वात्
स्वाद्योनेः योने रूढः रूढः प्रत्येव एव तिष्ठति तिष्ठति यः प्रत्यङ्गुपनतः उपनतस्तम् उपनत इत्युपनतः तम् वृश्चेत् सः स हि अभ्युपनतः उपनतः पञ्चारत्निम् उपनत इत्युपनतः पञ्चारत्निम् तस्मै पञ्चारत्निमिति पञ्चारत्निम् तस्मै वृश्चेद्यम् यम् उपैनम् येनमुत्तरः उत्तरो यज्ञः उत्तर इत्युत्तरः यज्ञो नमेदिति इति पञ्चाक्षरा पङ्क्तिः पञ्चाक्षरेति पञ्चाक्षराः पङ्क्तिः पाङ्क्तः पाङ्क्तो यज्ञः यज्ञ उपैनम् येनमुत्तरः उत्तरो यज्ञः उत्तर इत्युत्तरः यज्ञो नमति षडरत्निम् प्रतिष्ठाकामस्य षडरत्निमिति षट् अरत्निम् प्रतिष्ठाकामस्य षट् प्रतिष्ठाकामस्येति प्रतिष्ठाकामस्य षड्वै वा ऋतवः ऋतुष्वेव एव तिष्ठति सप्तारत्निम् पशुकामस्य सप्तारत्निमिति सप्तारत्निम् पशुकामस्य सप्तपदा पशुकामस्येति पशुकामस्य सप्तपदा षट्पदी सप्तपदेति सप्तपदा षट्पदी पशवः षट्पदी पशूनेव अवरुन्धे वृन्धे नवारत्निम् तेजस्कामस्य नवारत्निमिति नवारत्निम् तेजस्कामस्य त्रिवृता तेजस्कामस्येति तेजः कामस्य त्रिवृता स्तोमेन त्रिवृतेति त्रिवृता स्तोमेन सम्मितम् तेजः सम्मितमिति सम्मितम् तेजस्त्रिवृत्तेजस्वी त्रिवृदिति त्रिवृत् तेजस्येव भवत्येकादशारत्निमिन्द्रियकामस्य एकादशारत्निमित्येकादश अरत्निम् इन्द्रियकामस्यैकादशाक्षरा इन्द्रियकामस्येति इन्द्रियकामस्य एकादशाक्षरा त्रिष्टुक् एकादशाक्षरेत्येकादश अक्षरा त्रिष्टुकिन्द्रियम् इन्द्रियम् त्रिष्टुकिन्द्रियावी इन्द्रियाव्येव भवति पञ्चदशारत्निम् भ्रातृव्यवतः पञ्चदशारत्निमिति पञ्चदश अरत्निम् भ्रातृव्यवतः पञ्चदशः भ्रातृव्यवत इति भ्रातृव्यवतः पञ्चदशो वज्रः पञ्चदश इति पञ्चदशः वज्रो भ्रातृव्याभिभूत्यै सप्तदशारत्निम् भ्रातृव्याभिभूत्या इति भ्रातृव्याभिभूत्यै सप्तदशारत्निम् प्रजाकामस्य सप्तदशारत्निमिति सप्तदश अरत्निम् प्रजाकामस्य सप्तदशः प्रजाकामस्येति प्रजाकामस्य सप्तदशः प्रजापतिः सप्तदश इति सप्तदशः प्रजापतिः प्रजापतेः प्रजापतिरिति प्रजापतिः प्रजापतेराप्यै प्रजापतेरिति प्रजापतेः आप्त्या एकविंशत्यरत्निम् प्रतिष्ठाकामस्य एकविंशत्यरत्निमित्येकविंशति अरत्निम् प्रतिष्ठाकामस्यैकविंशः प्रतिष्ठाकामस्येति प्रतिष्ठाकामस्य एकविंशस्तोमानाम् एकविंश इत्येकविंशः स्तोमानाम् प्रतिष्ठित्यै प्रतिष्ठेति प्रतिष्ठा प्रतिष्ठित्या अष्टाश्रिः प्रतिष्ठित्या इति प्रतिष्ठित्यै अष्टाश्रिर्भवति अष्टाश्रिरित्यष्टाश्रिः भवत्यष्टाक्षरा अष्टाक्षरा गायत्री अष्टाक्षरेत्यष्टा अक्षरा गायत्री तेजः तेजो गायत्री
गायत्री गायत्री गायत्री यज्ञमुखम् यज्ञमुखम् तेजसा यज्ञमुखमिति यज्ञमुखम् तेजसैव एव गायत्र्या गायत्र्या यज्ञमुखेन यज्ञमुखेन संवितः यज्ञमुखेनेति यज्ञमुखेन संवित इति संवितः हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् गोविन्द